श्री श्री अस्य श्रीशालिग्रामस्तोत्रम् श्रीगणेशाय नमः अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्ठुप्छन्दः श्रीशालिग्रामस्तोत्र मन्त्रजपे विनियोगः युधिष्ठिरुवाच श्रीदेवदेवदेवे स देवतार्चनमुत्तमम् देव देव तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णां महाच्छेत्रवसुन्धरा शालिग्रामो भवेद्येवो देवीद्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्ति न संशयः आजन्म कृतपापाणां प्रायश्चितं य इच्छति शालिग्रामशिलावारि पापहारी नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् अस्नानोदकं पविन्नित्यं चक्राङ्गकितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्न्यष्टोमसहस्राणि वाजप्ययशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां च मिश्रितां विशेषतः पादजलेन विष्णोः योस्नाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डितास्फुटिता भिन्ना वह्नितग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना नास्तुतीर्नोपचारश्च शालिग्राम शिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्राम शिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो मध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्तति धत्ते सर्वसौख्यं ददाति च वासुदेवस्य जिह्वानि दृष्ट्वा पापः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते पिनं देवं कुर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पितवर्णं तु रक्त देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्येवो मोक्षदं च प्रकीर्तितं शङ्खचक्र कदा कुर्मः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा अस्थूलं मध्ये चक्रं प्रतिष्ठितम् पूर्णद्वारेण संकीर्णा पीतिरेखा च दृश्यते छत्राकारे भविद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे भोगस्तु शिरोपणि सुकाञ्चनम् चक्र काञ्चनवर्णानां लक्षणं वामपाश्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिग्नले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च मस्तके धारयेत् सदा विष्णो इष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रां शिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात्तस्म पूज्येत्त्वा यात्वा पूजितं चापि सर्वदा शालिग्रां शिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग् वर्णस्तु दृश्यते इप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्या गम्य कोटयः सर्वा नाशमायान्ति विष्णु कोटिजन्माघनाशनम् विष्णोः पादोदकं पित्वा कोटिजन्माघनाशनं तस्मादष्ट पापं भूमौ बिन्दुनिपातनात् इति श्रीभविष्योत्पुराणे श्रीकृष्णयुधिष्ठिरसंवादे सालिग्रामस्तोत्रं सम्पूर्णम्